अथ षष्ठोऽध्यायः शिवपुराण की श्रवण की विधि। श्री शांब सदाशिवाय नमः। शौनक उवाच सूत महाप्राज्ञ व्यासशिष्य नमस्तुते। धन्यस्त्वं सैव वर्योऽसि वर्णनीया महद्गुणः। श्रीमच्छिवपुराणस्य श्रवणस्य विधिं वद येन सर्वं लभेत् श्रोता सम्पूर्णं फलमुत्तमम्। सूत उवाच अथ ते सम्प्रवक्ष्यामि सम्पूर्णफलहेतवे विधिं शिवपुराणस्य शौनकश्रवणे मुने। दैवज्ञं च समाहूय सन्तोष्य च जनान्वितः मुहूर्तं शोधयेच्छुद्धं निर्विघ्नेन समाप्तये। वार्ता प्रेष्या प्रयत्नेन देशे देशे तथा शुभा भविष्यति कथा शैवी आगन्तव्यं सुवार्थिभिः। दूरे हरिकथा केचित् दूरे शङ्करकीर्तनाः श्रियःशूद्रादयो ये च बोधस्तेषां भवेत् यतः। देशे देशे सम्भवाये कीर्तनश्रवणोत्सुकाः तेषाम् आनयनं कार्यं तत्प्रकारार्थमादरात्। भविष्यति समाजोत्तर साधूनां परमोत्सवः पारायणे पुराणस्य शैवस्य परमाद्भुतः। श्रीमच्छिवपुराणाह्व रसपानाय चादरात् आयान्त्वरं भवन्तश्च कृपया प्रेमतत्पराः। नावकाशो यदि प्रेम्णा गन्तव्यं दीनमेककम् सर्वथा गमनं कार्यं दुर्लभा चक्षणस्थितिः। तेषाम् आह्वानमेवं हि कार्यं सा विनयं मुदा आगतानां च तेषां हि सर्वथा कार्य आदरः। शिवालये च तीर्थे वा वने वापि गृहेऽथवा कार्यं शिवपुराणस्य श्रवणस्थलमुत्तमं। कार्यं संशोधनं भूमिर्लेपनं धातु मण्डनं विचित्रा रचना दिव्या महोत्सव पुरस्सरं। गृहोपस्करमुद्धृत्य निखिलं तद् अयोग्यकम् एकान्ते गृहकोणे च दृश्ये यत्नान् निवेशयेत्। कर्तव्यो मण्डपोत्युच्चै कदलीस्तम्भमण्डितः फलपुष्पादिभिः सम्यक् विष्वक्पैतानराजितः। चतुर्दिक्षु ध्वजारोपः सुशोभनः सुभक्ति सर्वथा कार्या सर्वानन्दविधायिनी। सङ्कल्प्यमासनं दिव्यं शङ्करस्य परात्मनः वक्तुश्चापि तथा दिव्यम् आसनं सुखसाधनम्। शत्रूणां कल्पनीयानि सुस्थलानि यथार्हतः अन्येषां च स्थलान्येव साधारणतया मुने। विवाहे यादृशं चित्तं तादृशं कार्यमेव हि अन्या चिन्ता विनिर्वार्य सर्वा शौनकलौकिकी। उदङ्मुख भवेद्भक्ता श्रोता प्राक्पदनस्तथा व्युत्क्रमपादयोर्ज्ञेयो विरोधो नास्ति कश्चन। अथवा पूर्वदिग्ज्ञेया पूज्या पूज्यगमध्यतः अथवा सम्मुखे वक्तुः शत्रूणाम् आननं स्मृतम्। व्यासासन समारूढ यदा पौराणिको द्विजः असमाप्तौ प्रसङ्गस्य नमस्कुर्यान्न कस्यचित्। बालो युवाथ वृद्धो वा दरिद्रो वापि दुर्बलः पुराणज्ञा सदा वन्द्या पूज्यश्च सुकृतार्थिभिः। नीचबुद्धिं न कुर्वीत पुराणज्ञे कदाचन यस्य भक्त्रोद्गता वाणी कामधेनुःशरीरिणम्। गुरवः सन्ति बहवो जन्मतो गुणतश्च वै परो गुरुपुराणज्ञस्तेषां मध्ये विशेषतः। भवकोटिसहस्रेषु भूत्वा भूत्वा वसीततां यो ददाति परां मुक्तिं कोऽन्योस्तस्मात् परो गुरुः। पुराणज्ञ शुचिर्दख्य शान्तो विदितमत्सरः साधु कारुण्यवान् वाग्मी वदेत् पुण्यकथामिमम्। आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं कथा शिवपुराणस्य वाच्या सम्यक् सुधीमता। ये धूर्ता ये च दुर्वृत्ता ये चान्ये विजिगीषवः तेषां कुटिलवृत्तीनाम् अग्रे नैव वदेत् कथाम्। न दुर्जन समाकीर्णे न तो दस्यु समावृते देशे न धूर्तसदने वदेत् पुण्यकथामिमाम्। कथाभिरामा कर्तव्यो मध्याह्ने हि मुहूर्तकं मलमूत्रोत्सर्जनार्थं तत्कथा कीर्तनान्नरैः। भक्ताक्षौरं हि संकार्यं दिनादर्वाग्व्रताप्तये कार्यं संक्षेपतो नित्यकर्म सर्वं प्रयत्नतः। भक्तो पार्श्वे सहायार्थम् अन्यस्थाप्यस्तथाविधः पण्डिता संशयच्छेता लोको बन्धनतत्परः। कथाविघ्नविनाशार्थं गणनाथं प्रपूजयेत् कथाधीशं शिवं भक्त्या पुस्तकं च विशेषतः। कथं शिवपुराणस्य शृणुयात् आदरात् सुधीः श्रोतासु विधिना शुद्धचित्तप्रसन्नधीः। अनेका कर्म विभ्रान्तः कामादि षड्विकारवान् त्रैण पाखण्डवादी च भक्ता श्रोता न पुण्यभाक्। लोकचिन्तं धनागार पुत्रचिन्तं व्युदस्य च कथाचित्तः शुद्धमती स लभेत् फलमुत्तमम्। श्रद्धा भक्ति समायुक्ता नान्यकार्येषु लालसाः बाह्यताश्रयो व्यग्रा श्रोतारा पुण्यभागिनः।
अभक्ता ये कथां पुण्यं शृण्वन्ति मम नराधमाः तेषां श्रवणजं नास्ति फलं दुःखं भवे भवे असम्पूज्य पुराणं ये यथाशक्त्या ह्युपायनैः शृण्वन्ति मम कथं मूढा स्युदरिद्रानपावनाः कथायं कथ्यमानायं गच्छन्त्यन्यत्र ये नराः भोगान्तरे प्रणश्यन्ति ते सन्दारादिसम्पदः शोष्णीषामस्तकाये च शृण्वन्ति मम कथं नराः तत्पुत्रश्च प्रजायन्ते पापिनः कुलदूषकाः ताम्बूलं भक्षयन्तो ये शृण्वन्ति मम कथां नराः स्वाभिष्ठं खादयन्त्येतात् नरके यमकिङ्कराः ये च तुङ्गासनारूढा शृण्वन्ति मम कथं नराः युक्ता ते नरकान् सर्वं ततः का भवन्ति ये विराज्यासनारूढा शृण्वन्ति मम कथं नराः भुक्त्वा ते नरकान् सर्वं ततः का भवन्ति ये विराज्यासनारूढा शृण्वन्ति मम कथां शुभं भुक्त्वा ते नरकान् सर्वं विषभुक्षा भवन्ति वै असम्प्रणम्य वक्तारं कथं शृण्वन्ति ये नराः भुक्त्वा ते नरकान् सर्वान् भवन्ति अर्जुनपादपाः अनातुराशयाना ये शृण्वन्ति मम कथं नराः भुक्त्वा ते नरकान् सर्वान् भवन्ति अजगरादयः भक्तो समासनारूढा ये शृण्वन्ति कथाम् इमं गुरुतल्पासमं प्राप्यते नारकैः सदा ये निन्दन्ति च वक्तारं कथां चेमं सुपावनीं भवन्ति शुनका भुक्ता दुःखं जन्मशतं हिते कथायां वर्तमानायं दुर्वादं ये वदन्ति भुक्त्वा ते नरकान् घोरन् भवन्ति कर्तभास्ततः कदाचिन्नापि शृण्वन्ति कथामेतं सुपावनीं युक्त्वा ते नरकान् घोरन् भवन्ति वनशूकराः कथायां कीर्त्यमानायं विघ्नं कुर्वन्ति ये खलाः कोट्यब्दं नरकान् भुक्ता भवन्ति ग्रामशूकराः एवं विचार्य शुद्धात्मा श्रोता वक्तृ सुभक्तिमान् कथाश्रवणहेतोर्हि भवेत् प्रीत्योदतः श्रुतिः कथाविघ्नविनाशार्थं गणेशं पूजयेत् पुरा नित्यं सम्पाद्य संक्षेपत्रायश्चित्तं समाचरेत् नवग्रहांश्च सम्पूज्य सर्वतो भद्रदैवतं शिवपूजोक्तविधिना पुस्तकं तत्समर्चयेत् पूजनान्ते महाभक्त्या करो बद्ध्वा विनीतकः साक्षात् शिवस्वरूपस्य पुस्तकस्य स्तुतिं चरेत् श्रीमच्छिवपुराणाख्या प्रत्यक्षस्त्वं महेश्वरः श्रवणार्थं स्वीकृतोऽसि सन्तुष्टो भव वै मयि अनवरतो मदीयोऽयं कर्तव्यः सफलस्त्वया निर्विघ्नेन सुसम्पूर्णं कथाश्रवणमस्तु मे अवाग्धिमग्नं दीनं मां समुद्धर भवार्णवात् कर्मग्राहगृहीताङ्गं दासोऽहं तव शङ्कर एवं शिवपुराणं हि साक्षात् शिवस्वरूपकं तुत्वादिनवच प्रोच्य भोक्तु पूजं समारभेत् शिवपूजोक्तविधिना वक्तारं च समर्चयेत् सपुष्पावस्तभूषाभिर्धूपदीपादिनाचरेत् तदग्रे शुद्धचित्तेन कर्तव्यो नियमस्तदा आसमाप्ति यथाशक्त्या धारणीयः सुयत्नतः व्यासरूपा प्रबोधाग्र्य शिवशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय वदनं पञ्चविप्राणं कार्यं वै कस्य भक्तितः शिवपञ्चार्णमन्त्रस्य जपकार्यश्च तैषरा इत्युक्तस्ते मुने भक्त्या कथाश्रवणसद्विधिः श्रोतॄणां चैव भक्तानां किमन्यत् श्रोतुमिच्छसि इति श्रीस्कन्दमहापुराणे पुराणमाहात्म्ये श्रवणविधिवर्णनं नाम षष्ठोऽध्यायः।